गुरुः सर्वोत्तमः श्रीधान्येषु लघुत्तमः कार्येषु परं महत्तमः श्रीधान्येषु लघुत्तमः कार्येषु परं महत्तमः अणुरेव कणिकाः कोणाग्रः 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 मातुः अङ्के विरलोद्भूतः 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 मस्तके रचितं चन्दनतिलकं मस्तके रचितं चन्दनतिलकम् अणुप्रियङ्गुरिति नाम्ना ख्यातं श्रीधान्येषु लघुत्तमः कार्येषु परं महत्तमः श्रीधान्येषु लघुत्तमः कार्येषु परं महत्तमः हरितोज्ज्वल पल्लवशोभा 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 सूचीमुख सङ्कीर्णपर्णा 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 अग्न्यस्तत्र तृणसम्भ्रान्तः अग्न्यस्तत्र तृणसम्भ्रान्तः अणुप्रियङ्गुः कृषिवलज्ञातः श्रीधान्येषु लघुत्तमः कार्येषु परं महत्तमः श्रीधान्येषु लघुत्तमः कार्येषु परं महत्तमः सबला